भवकथामृतम् तप्तजीवनम् कविभिरीडितम् कल्मषापहम् श्रवणमङ्गलम् श्रीमदाततम् भुवि गृह्णन्ति ये भूरिदाजना। श्री रामकृष्ण वॉज अ लिविंग एम्बॉडीमेंट ऑफ गॉडलीनेस। His sayings are not those of merely learned man, but are pages from the book of life. Mahendranath Gupta, or M, has recorded his sublime utterances with stenographic precision. Sri Ramakrishna Kathamrut, or the Gospel of Sri Ramakrishna, contains the conversation of Sri Ramakrishna from February 1882 to 1886 during M's visits. This book is translated into several languages. Dr. Rupa, retired professor and head of Sanskrit department of Maharaja Mahavidyalaya of Mysuru and president of Mysuru Sanskrit Pratishthanam Mysuru, has translated it into Sanskrit. Ramakrishna Math Kamarpukur is presenting the selected portion from this book in audio and video format for the benefit of devotees. Hope you will enjoy hearing God's words in Deva Bhasha. Shri Gurudev Shri Ramakrishnamrutam. Rachayitri Dr. Rupa Mysuru. Shravana Shukla Dashami Guruvasaraha दक्षिणेश्वरे मास्टरस्य सह त्रयोदश भागः भगवद्ध्यानात् भ्रमः न भवति। परमहंसः मनुष्यस्य अन्तः प्रचलन्तं विचारं जानाति, सः इदानीं वदन्नस्ति। परमहंसः चैतन्यस्य ध्यानात् मनुष्यः अचैतन्यः न भवति। शिवनाथः कदाचित् भगवतः ध्यानं यदि अतिक्रियते तर्हि शिरः दुष्टं भवति इति अवदत्। तदर्थं मया चैतन्यस्य ध्यानं क्रियते चेत् मनुष्यः अचेतन भवति वा इति उक्तम्। मास्टर् आम्, इदानीं मया अर्थः ज्ञातः। नित्यचैतन्यस्वरूपे मनसः स्थापनेन मनुष्यः चैतन्यहीनः कथं भवति? श्रीरामकृष्णः संतोषेण, त्वयि भगवत कृपा अस्ति इति कारणात् त्वमेतत् अवगतवान्। तस्य कृपा नास्ति चेत् संदेहानां निवृत्तिः न भवति। भगवत कृपा प्राप्ता अस्ति चेत् निर्भयत्वेन भवितुं शक्यते। पितुः हस्तं गृहीतवतः शिशोः पतनं कदापि भवेत्, किन्तु यस्य शिशोः हस्तं पिता एव गृहीतवान् भवति तस्य शिशोः पतन संभव एव नास्ति। तथा एव यम भगवान एव गृहीतवान भवति तस्य पतन संभव एव नास्ति। यह अतीव व्याकुलतया भगवन्तं प्रार्थयति, तस्य दर्शनार्थं साधनं करोति, सः भगवत कृपां प्राप्नोति। शिशुः स्वस्य मातुः कृते व्याकुलतया रुदन् भवति चेत् दयावती तस्य माता आगत्य आत्मानं दर्शयति। मास्टरे, भगवान् अस्माभिः अटनीयमेव किमर्थं कारयेत् इति आलोचना आगता। तस्याः उत्तरमिव परमहंसः सहसा वदन् अस्ति। परमहंसः, अस्माभिः किञ्चित् अटनीयमिति यत् तत् तस्य इच्छा, भगवतः इच्छा। अस्माभिः तस्य अन्वेषणं क्रियते चेत् सः विनोदम् अनुभवति। देवः स्वस्य लीलाशक्त्या एतं संसारं सृष्टवान्।
तस्य एषा लीला शक्तिः एव महामाया इति व्यपदिष्यते। सा महामाया स्वपाशैः अस्मान् बद्ध्वा स्थापितवती अस्ति। अतः तेभ्यः पाशेभ्यः मुक्ताः भवितुं सा शक्तिस्वरूपिणी प्रार्थनीया। यतः एते पाशाः छिन्नाः भवन्ति तदेव भगवतः दर्शनं लभ्यते। श्रीरामकृष्णः वचनम् अनुवर्तयन् अस्ति। श्रीरामकृष्णः आदिशक्तिः प्रसन्ना भवति चेत् भगवत्कृपा लभ्यते। महामाया अपि भगवद्रूपा एव। तया अस्मभ्यम् अज्ञानमिति अवगुण्ठनं स्थापितमस्ति। सा तम् अवगुण्ठनं निष्कासयति चेदेव अस्माभिः भगवत्साक्षात्कारं प्राप्तुं शक्यते। शक्तिपूजापद्धतिः। शक्तिः जगतः मूलाधारा। आदिशक्तिः एव अविद्यारूपा। आदिशक्तिः एव विद्यारूपा। अविद्या मोहकारिणी। सा कामकाञ्चने सृष्ट्वा ताभ्याम् अस्मान् मोहयति। विद्या भक्ति दया ज्ञान प्रेमाणि करोति। एतानि अस्मान् भगवन्तं प्रति नयन्ति। अविद्यायाः अपि प्रसन्नता सम्पादनीया। तदा सा मोहावरणं निष्कासयति। अतः एव शक्तिपूजापद्धति आचरेण आगता अस्ति। विविधभावैः भक्ताः शक्तिं पूजयन्ति। अहं दास्य सख्यभावाभ्यां द्वे वर्षी यापितवान्, किन्तु मम स्वाभाविकभावः सन्तानभावः। सर्वा स्त्री शक्तिरूपिणी। पश्चिम भारते विवाह समये वधुः स्वहस्ते एकं खड्गं गृह्णाति। वंगदेशे पूगकर्तरीं गृह्णाति। एतस्य अर्थः शक्तिरूपिण्याः तत्कन्यायाः साहाय्येन वरः मायापाशं खण्डयति इति। एषः एव वीरभावः। अनेन भावेन अहं पूजां न कृतवान्। मदीयः भावः सन्तानभावः। भगवत्साक्षात्कारः प्राप्यते चेत् भगवतः बहिस्तनम् ऐश्वर्यम्। तस्य जगतः ऐश्वर्यं विस्मर्यते। भगवद्दर्शनप्राप्यनन्तरं तस्य ऐश्वर्यस्य भावना भक्तस्य मनसि न तिष्ठति। भक्तः भगवद् आनन्दे एकवारं मग्नः भवति चेत् तस्य मनसि अन्य कोऽपि भावः न भवति। कदाचित् कोऽपि हनुमन्तम् अद्य का तिथिः इति पृष्टवान् इति। तदा हनुमान् अवदत् इति। भ्रातः तिथिः वासरः नक्षत्रम् इत्यादिकं किमपि मया न ज्ञातमस्ति। अहं केवलं रामचिन्तनं कुर्वन् अस्मि इति। स्थापकाय च धर्मस्य सर्वधर्म स्वरूपिने अवतार वरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।